दक्षो विरिञ्च तनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौगाः दैत्यं सहस्रकवचं कवचैः परीतं सहस्रवत्सर तपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरो भवन्तौ शिष्टैककङ्कटममुं नहतां सलीलम् अन्वाचरन् उपदिशन् अपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोदते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारं कामो वसन्तमलयानिल बन्धुशाली कान्ताकटाक्षविषिगैर्विकसत् विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्दसुराङ्गनावो मन्मानसन्द्विगजुषध्वमिति ब्रुवानः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शय स्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रभयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनि भवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनयारजोन्धो नाद्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमगत्सतु कृत्तशीर्षः देवप्रसादितहरात् अथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हर हर नमः पार्वतीपतये हर हर महादेवा।